स्वात्मानः विवेचनचञ्चवः प्रियदर्शकाः नमस्कारः। स्वागतम् अत्र भवतां सर्वेषां विविधविधाभिः लसितायां संस्कृतप्रचारप्रसारवत्यां वार्तावल्याम्। एषाहं सिद्धिदात्री, मया सह विद्यते सत्यप्रिया। सप्ताहस्य प्रदीर्घकालं व्यतीत्य अहमपि महत्या उत्कण्ठया अत्र समागतास्मि। सिद्धिदात्री, मन्ये सप्तदिनात्मकः कालस्तु प्रदीर्घोऽस्ति। अहमपि दर्शकान् आमोदयितुं रञ्जयितुम् उत्सुका तिष्ठामि, किन्तु वार्तावल्याः अभिनवाङ्कसाधनाय मन्ये कालोऽयम् अल्पीयानेव। एतदर्थं नानाविधप्रयासाः विधेयाः भवन्ति, अथ च निश्चेषोऽपि अस्माकं सहकारिवर्गः अशेषसप्ताहाय निरलसं कार्यमाचरति। ततोऽनन्तरमेव वार्तावल्यां मनोरमत्वम् आविर्भवति। सत्यं। तर्हि किमस्ति अद्यतनस्य अङ्कस्य वैशिष्ट्यं? ज्ञापयामि। नवदिल्ल्याम् अचिरमेव सम्पन्नं विश्वप्राच्यविद्यासम्मेलनविषयकं वृत्तं, लालबहादुरशास्त्री संस्कृतविद्यापीठस्य दीक्षान्तसमारोहविषयकं विशिष्टं वृत्तं, गीतस्पर्धायाः निर्णयोद्घोषणम्, अभिनवञ्च स्पर्धागीतम् अद्यतनाङ्के वैशिष्ट्यं भजन्ते। अहो, बहुविधाः घटनाः। तदर्थञ्च प्रयासोऽपि आवश्यकः। उक्तञ्च उद्यमेनैव सिद्ध्यन्ति कार्याणि न मनोरथैः। उद्यमस्यैव महिमानं ख्यापयति अत्र अद्यतनं सुभाषितम्। उद्योगिनं पुरुषसिंहमुपैति लक्ष्मीः, दैवेन देयमिति का पुरुषाः वदन्ति। दैवं निहत्य कुरु पौरुषमात्मशक्त्या, यत्ने कृते यदि न सिद्ध्यति कोऽत्र दोषः। उद्यमी व्यक्ति के पास ही लक्ष्मी जाती है। भाग्य से मिलेगा ऐसा तो अज्ञानी कहते हैं। भाग्य के सहारे न रहकर पुरुषार्थ करना चाहिए। प्रयत्न करने पर भी यदि सफलता न मिले तो क्या कमी रह गई, इसकी खोज करनी चाहिए। Money visits only the industrious. It is the ignorant who believe in destiny. Without depending on fate, one must labor. If success evades despite efforts, then find out where you fell short. सत्यं। दैवं दैवम् इति तु नोचितं, न वयं कापुरुषाः अपि तु उद्यमशीलाः। उद्यमशीलतामेव लक्षयन्ति जगतः नानाविधघटनाक्रमाः। तत्सूचयन्त्यः प्रस्तूयन्ते राष्ट्रियाः अन्ताराष्ट्रियश्च मुख्याः प्रवाहिवार्ताः। प्रधानमंत्री नरेंद्र मोदी मलेशिया देशे सम्पन्ने 10मे पूर्व एशिया देशीये शिखर सम्मेलने उपस्थितोऽभवत्। असौ तत्र सम्बोधितवान् यत् न केनापि राष्ट्रेण आतङ्कवादः आश्रयणीयः समर्थनीयो वा। पश्चाच्च तेन तत्र रामकृष्ण मिशन संस्थायां स्वामी विवेकानन्दस्य प्रतिमायाः अनावरणम् अपि अकारि। संसदः शीतकालिकं सत्रम् आरब्धं। सत्रेऽस्मिन् वस्तुसेवाकर विधेयकं समेत्य अन्येषां महत्वाधायि विधेयकानां पारितो भवितुं भृशं सम्भावना। वस्तुसेवाकर विधेयकरोधम् उद्दिश्य प्रधानमन्त्री कांग्रेसाध्यक्षां सोनिया गान्धिनं मनमोहन सिंहं च आहूय मिलितवान्। केन्द्रीय नागर विकास मंत्री वेंकैया नायडुः ई-लाला इत्याख्यम् अन्तर्जालीय वाणिज्यिकद्वारं समारब्धवान्। साधारणवाणिज्यस्य योगः अन्तर्जालीयस्थानकं यावत् कर्तुम् एतदुद्देश्यम्। लाभाय वाणिज्यम् इति प्रेरणेन सह अग्रिमवर्षस्य मार्च मासं यावत् 50,000 विक्रेतारः अत्र सूचीबद्धाः करिष्यन्ते। जम्मू प्रान्तस्य कटरा क्षेत्रे उदग्रविमानस्य दुर्घटनायां तत्र समारूढाः 7 जनाः मृत्युम् उपागताः। उदग्रविमानेन जनाः वैष्णोदेवीं प्रति नीयमानाः आसन्। बहुस्तरीय प्रक्षेप्यास्त्ररोधितन्त्रस्य विकासप्रयासान्तर्गतम् ओडिसा प्रान्तस्य बालासोरतटात् स्वदेशनिर्मितस्य पराध्वन्यवरोधकप्रक्षेप्यास्त्रस्य परीक्षणं जातम्। एतत् उच्चस्तरीय वायवीय प्रतिरक्षणप्रक्षेप्यास्त्रनाम्नापि ज्ञायते। मणिपुर विधानसभोपनिर्वाचने प्रथमवारं भाजपादलेन विजयोऽधिगतः। राज्ये थाङ्गमे बेन्द् थोञ्जु इति विधानसभास्थानद्वयम् एतद्दलेन विजितम्। अपरत्र मिजोरमे कांग्रेसदलेन विजयश्रीः अर्जिता। वाराणस्याः गङ्गातटे देवदीपावलीपर्व समायोजितं, यत्र महता सम्मर्देन सहस्रदीपैः सह नीराजनं विहितम्।
धारणेयं यत् भगवता शिवेन त्रिपुरासुरस्य संहारहर्षप्रकर्षे देवैरिदं पर्व आमानितम् आसीत्। नागपुरस्य रामटेकक्षेत्रस्थे कविकुलगुरु कालिदास संस्कृत विश्वविद्यालये कालिदास महोत्सवस्य आयोजनं जातम्। महोत्सवेऽस्मिन् संस्कृतविद्वद्भिः कालिदासीयकृतयश्चर्चिताः। एतत् सममेव सांस्कृतिकी प्रस्तुतिरपि जनानां मनांसि अरञ्जयत्। बांग्लादेशे द्विविपक्षिनेतारौ युद्धापराधाभियोगे तत्रत्य न्यायालयादेशेन मृत्युदण्डम् उपागतौ। सलाहुद्दीन कादिर चौधरी अली अहसान मोहम्मद मुजाहिदयोः उपरि 170 ख्रीष्टाब्दीये युद्धे पाकिस्तान समर्थनारोपः आसीत्। पैरिसातङ्क्याक्रमणात् परं यूरोप महाद्वीपे शरणार्थिनो नैकसमस्याभिः ग्रस्ताः दृश्यन्ते। फ्रान्सदेशस्य प्रधानमन्त्रिणा सूचितं यत् यूरोपीयदेशेषु इतोप्यधिकं शरणार्थिनः प्रवेशाय कथमपि स्वीकर्तुं न शक्यन्ते। सिद्धिदात्री, जानासि संस्कृतभाषायां वार्ताप्रसारणादिकं तावत् अस्यै आधुनिकताम् आपादयति? सत्यम्। अस्या एव भाषायाः प्रचारप्रसाराय समर्पितविविधसंस्थासु दिल्लीस्थं लालबहादुरशास्त्रिसंस्कृतविद्यापीठम् अग्रगण्यम्। तत्र अनतिचिरमेव दीक्षान्तसमारोहः सम्पन्नः। प्रस्तूयते तत् समारोहविषयकम् एकं वृत्तम्। नवदिल्लीस्थेन श्रीलालबहादुरशास्त्री राष्ट्रीय संस्कृत विद्यापीठेन 15 दीक्षान्तसमारोहः महता उल्लासेन आमानितः। अवसरेत्र चतुर्भ्यः संस्कृतविद्वद्भ्यः महामहोपाध्याय इत्युपाधिः समर्पितः। अथ च अन्येभ्यश्च चतुर्भ्यः संस्कृतविद्वद्भ्यः वाचस्पतिरिति उपाधिः प्रदत्तः। सममेव 17,1600 छात्रेभ्यः उपाधयो वितरिताः। अहमस्मात् विद्यापीठात् वेदाङ्गानां संस्कृतशास्त्राणां च अध्ययनं कृतवान् अस्मि। ममेदं सौभाग्यं यत् अस्मात् विद्यापीठात् विविधानां शास्त्राणाम् अध्ययनस्य अवसरोऽयं सम्प्राप्तः। अस्मिन्नवसरे मुख्यातिथिरूपेण समागतया मानवसंसाधनविकासमन्त्रिपदमारूढया श्रीमती स्मृति ईरानीवर्यया प्रोक्तं यत् श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठ परिसरे एक केंद्रीय संस्कृत ग्रंथालयः स्थापितः भवेत् इति। दीक्षांत समारोहावसरे कुलपतिना औपनिषदिकमन्त्रैः अनुशिष्टाः इमे विद्यास्नातकाः निश्चप्रचमेव सत्यं वद, धर्मं चर, स्वाध्यायान्मा प्रमदः चेत्यादीनां मन्त्रांशानां संकल्पनाभिः सकलमपि वैश्विकसमाजाय भारतीयप्राचीनविद्यानां निदर्शनं प्रबोधनं च कारयिष्यन्ति। चित्रांकनकारेण मलकीत सिंहेन सह अहं सुनील जोशी, डीडी न्यूज़, दिल्ली। न केवलं भारते अपितु विश्वस्य विविधभागेष्वपि संस्कृतसमाराधकाः यत्र तत्र विराजन्ते। मन्ये संस्कृते एव विविधभाषा संस्कृतसभ्यतानां मूलम् अधिगम्यते। इदं चैव अनुसन्धातुकामाः वैश्विकविद्वांसः गतसप्ताहे नवदिल्ल्यां समवेताः आसन्। जानामि, प्राच्यविद्यां सङ्केतयसि। संस्कृतकारणादेव प्राच्यविद्याविषयोऽपि लोकानाम् आकर्षणकेन्द्रम्। एनाम् एवाधिकृत्य सद्यः एव दिल्लीनगरे तत्रापि राष्ट्रपतिभवने प्रथमम् अन्ताराष्ट्रियं प्राच्यविद्यासम्मेलनं सम्पन्नम्। प्रस्तूयते अस्य विशिष्टसमायोजनस्य एकं विवरणम्। भारत, रशिया, जर्मनी, इटली, रोमानिया, मॉरिशस, अर्जेंटीनादि भिन्नभिन्नदेशैः समवेताः इमे विद्वज्जनाः प्राच्यविद्याविषये गहनपरिचर्चारताः लक्ष्यन्ते। प्राच्यविद्या नाम इतिहास, संस्कृति, धर्म, भाषा, साहित्य, दर्शन, शास्त्रादि विविधांगानां समाकलनपूर्वकं भारतस्य अध्ययनरूपिणी परिज्ञायते। अस्याः एव व्यापकविद्यायाः साङ्गोपाङ्गं परिशीलनार्थम् अवगाहनार्थं च वर्तमानमासे 21 दिनात् आरभ्य नवदिल्ल्यां राष्ट्रपतिभवने त्रिदिवसीयम् आद्यं विश्व प्राच्यविद्यासम्मेलनमेकम् आयोजितम्।
भारतीय सांस्कृतिक संबंध संवर्धन परिषदः सहयोगपूर्वकम् अस्य प्राच्यविद्या सम्मेलनस्य शुभारम्भः राष्ट्रपतिना प्रणब मुखर्जी महाभागेन विहितः। It's indeed a great pleasure and privilege for me to be present amidst you this morning. We welcome you all to the first ever International Conference of Indologists being hosted at the Rashtrapati Bhavan. अवसरेऽस्मिन् विदेश व्यवहार मन्त्री सुषमा स्वराजः, भारतीय सांस्कृतिक संबंध संवर्धन परिषदः च अध्यक्षः प्रोफेसर लोकेश चन्द्रः अपि सहभागम् आवहताम्। प्रसंगेऽस्मिन् प्रथमवारमेव प्रवर्तितः प्रतिष्ठापूर्णः प्राच्यविद्याविद् इति बहुमानः राष्ट्रपतिना जर्मनी देशीयाय विदुषे प्रोफेसर हाइन्रिश फ्राइहर फोन स्टीटेनक्रोन वर्याय उपाहृतः। बहुमानमेतत् सविनयं स्वीकृत्य जर्मनी देशीयः प्राच्यविद्याविद्वान् प्रोफेसर हाइन्रिश फ्राइहर फोन स्टीटेनक्रोनः प्रावोचत् यत् गौरवेणानेन असौ अतितराम् अभिभूतः। Today, it is not easy for me to find the right words for expressing my deep gratitude to the people of India and to the Indian Council of Cultural Relations for bestowing upon me the Distinguished Indologist Award. भारतीय प्रतिनिधिषु अग्रेवर्तिना डॉक्टर सत्यव्रत शास्त्रिणा प्राच्यविद्यायाः विधाद्वयं विशदीकृत्य वेदकालादारभ्य इदानीं यावत् अस्याः विद्यायाः प्रदीर्घपरम्परा व्याख्याता। संस्कृत महाकोश निर्माण विषयकः महत्वाकांक्षी प्रकल्पोऽपि तेन विज्ञापितः। Classical Indology, the study of ancient India, is an ongoing process. It has rich past, rich present, and hopefully equally rich future. It cannot exhaust itself. It has both width and depth, newer and newer explorations and discoveries, and the revisiting of the old ones will throw into its vortex newer and newer information. India will continue opening up new vistas to those who want to dig deeper into it. That is what Indology is, the study of India, the incredible India. आङ्ग्लभाषया सहैव भारतस्य तमिळ, हिन्दी, संस्कृत भाषासु प्रावीण्यम् आदधानेन चेक् गणतन्त्रस्य प्रतिनिधिना यारोस्लाव वात्सेक् वर्येण प्राच्यविद्या ज्ञानस्य नानाविध शाखानां स्रोतोरूपिणी प्रकीर्तिता। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते स्वाहा. So I think it stands not only for the sort of metaphysical background of our universe, but also for Sanskrit and all its component parts. It's full, and when full arises from full, and when you take full from full, it remains full. Yeah, so I think in a brief way it would be defined very exactly. त्रिदिवसीय सम्मेलनस्य अन्यतमसत्रे ख्यातनाम्ना भारतीय मनीषिणा डॉक्टर कर्णसिंहेन उपनिषदां प्रबोधनविषये विशेषव्याख्यानमेकं प्रस्तुतम्। नवंबर मासीये त्रयोविंशे दिने सम्मेलनमिदं पौनःपुन्येन एवंविध सत्राणाम् आयोजनाय समाह्वानपूर्वकं परिसमाप्तम्। वृत्ताङ्कनाय सिद्धिदात्री भारद्वाज सहकृता अहमस्मि मंगला कौठेकरः, डीडी न्यूज़, नवदिल्ली। प्राच्यविद्या इयं पुरातनकालमिव आधुनिकेऽपि काले तथैव महत्वाधायिनी। ननु कालातीतैव। कालमेव विशदीकरोति अस्माकम् अद्यतनं सरल संस्कृत शिक्षणम् एहि जानीमस्तावत्। अभिवादनम्।
स्वागत है आप सबका संस्कृत शिक्षण के आज के इस नूतन अंक में। पिछले शिक्षण में आपने जाना भारतीय कालगणना के बारे में। आज हम बात करेंगे संस्कृत में समय की शब्दावली का प्रयोग कैसे किया जाता है। संस्कृत में घंटे को कहते हैं होरा और इंग्लिश में आर। देखिए कितनी समानता है होरा और आर। घंटे के 4 भाग होते हैं। तो हमारा पहला वाक्य है होरायाः 4 भागाः भवन्ति। होरायाः 4 भागाः भवन्ति। ये 4 भाग हुए। सपाद अर्थात सवा, अर्ध मतलब आधा, पादोन अर्थात पौने और पूर्ण अर्थात 1 घंटा। हिंदी में हम जैसे कहते हैं 7 बजे, संस्कृत में सप्तवादनम का प्रयोग किया जाता है और सपाद लगा के सपाद सप्तवादनम। उदाहरण के लिए प्रातः सपाद सप्तवादने बालाः विद्यालयं गच्छन्ति। प्रातः सपाद सप्तवादने बालाः विद्यालयं गच्छन्ति। सपाद सप्तवादने जैसे हिंदी में 7:15 बजे यानी कि 7:15, उसके लिए हम संस्कृत में कहते हैं सपाद सप्तवादनम। पादोन 1 वादने विद्यालयस्य अवकाशः भवति। पादोन 1 वादने विद्यालयस्य अवकाशः भवति। हिंदी में जब हम पौने शब्द का प्रयोग करते हैं, संस्कृत में उसकी जगह पादोन शब्द का प्रयोग होता है। पादोन अर्थात 15 मिनट कम। अब आधे घंटे के लिए संस्कृत में क्या शब्दावली है ये जानते हैं। वार्तावली कार्यक्रमस्य प्रसारणं शनिवासरे सायंकाले 7:30 भवति। वार्तावली कार्यक्रमस्य प्रसारणं शनिवासरे सायंकाले 7:30 भवति। आधे को कहते हैं अर्ध और आधे के साथ यानी कि सार्ध, तो 7:30 का अर्थ हुआ 7:30 बजे। वार्तावल्याः पुनः प्रसारणं बुधवासरे 3:30 भवति। वार्तावल्याः पुनः प्रसारणं बुधवासरे 3:30 भवति। 3:30 अर्थात 3:30 बजे। बुधवार को वार्तावली का पुनः प्रसारण 3:30 बजे होता है। तो आज हमने सीखा 1 घंटे के 4 भाग, सपाद, अर्ध, पादोन और पूर्ण। तो आप सब शनिवार और बुधवार को नियमित रूप से देखते रहिए वार्तावली। मेरा समय हो गया है आपसे अनुमति लेने का। अगले सप्ताह फिर मिलेंगे, तब तक के लिए नमस्कार, शुभमस्तु। सिद्धिदात्री दिनचर्याक्रमे लघूनां संस्कृतवाक्यानां संवादस्तु सुगमः, परन्तु किं काव्यरचनमपि उत वा काव्यलेखनमपि सुगमः? सुकरः एव स्यात्। अस्मदीयाः गीतानुवादस्पर्धकास्तु एतदेव सत्यापयन्ति। अस्मिन् सप्ताहेऽपि 40 प्रायाः अनुवादाः अस्माभिरधिगताः। कैश्चित्तु स्वरबद्धोऽपि गीतानुवादः प्रेषितः। हर्षातिशय विषयोऽस्ति यत् 12 कक्षायामधीयानेन प्राञ्जलशुक्लनामधेयेन एकेन छात्रेण उत्तरप्रदेशे दाण्डीग्रामतः अनुवादः प्रेषितः। स्पर्धेयम् अनुदिनं भूयो भूयः लोकप्रियताम् आवहति। केनडादेशादपि गीतानुवादः अधिगतः। परिणामं तावत् घोषयतु। अहं तु उत्सुकास्मि विजेतृनाम परिज्ञानाय। सूचयामि। तर्हि अजीब दास्ता है ये कहाँ शुरू कहाँ खत्म इति गीतस्य अनुवादस्पर्धायाः विजेतास्ति रांचीतः श्री विन्ध्याचल पाण्डेयः। विजेतृवर वर्धापनानि सन्तु ते गृह्यतामुपायनम्। अलम अलम तव गीतेन शृणु तावत् विजयी गीतम्। अजीब दास्ता है
आख्यानमद्भुतमिदम् आद्यन्तहीनतां गतं गन्तव्यमावयोः च किं तेनैव न मया गतम् आख्यानमद्भुतमिदम् आद्यन्तहीनतां गतं गन्तव्यमावयोः च किं तेनैव न मया गतम् रोशनी के साथ क्यों धुआं उठा चिराग से कथं समं तु दीप्तिना धूमोत्थितः तु दीपतः कथं समं तु दीप्तिना धूमोत्थितः तु दीपतः स्वप्नम् इदं विलोकये यजाग्रतास्मि स्वप्नतः आख्यानमद्भुतमिदम् आद्यन्तहीनतां गतं गन्तव्यमावयोः च किं तेनैव न मया गतम् वर्धापनं ते मङ्गलं गतात्मनि तु कस्यचित् वर्धापनं ते मङ्गलं गतात्मनि तु कस्यचित् पार्श्वं नियत्तु कस्यचित् दुरङ्गतोऽसि सर्वतः आख्यानयद्भुतम् इदम् आद्यन्तहीनतां गतं गन्तव्यमावयोः च किं तेनैव न मया गतम् असज्य प्रेम्णि कस्यचित् नवं जगत् करिष्यसि असज्य प्रेम्णि कस्यचित् नवं जगत् करिष्यसि सायम् इदं यदा भवेत् त्वमे स्मृतं गमिष्यसि आख्यानमद्भुतम् इदम् आद्यन्तहीनतां गतं गन्तव्यमावयोः च किं तेनैव न मया गतम् अहो स्पर्धेयम् अवसिता नहीं नहीं इयं तु अविरलगत्या प्रवहमाना सद्यस्तनस्पर्धायां विजेतृपदम् अधिगन्तुम् असफलाः अपि भवन्तः हतोत्साहाः मा स्युः। रुक जाना नहीं तू कहीं हार के कांटों पे चल के मिलेंगे साए बहार के। इम्तिहान चलचित्रगतं विनोदखण्डाभिनीतम् इदमेवास्माकीनम् अभिनवं स्पर्धागीतम्। रुक जाना नहीं तू कहीं हार के कांटों पे चल के मिलेंगे साए बहार के। रुक जाना नहीं तू कहीं हार के कांटों पे चल के मिलेंगे साए बहार के। अस्य गीतस्य गेयतानुकूल मौलिकानुवाद प्रेषणार्थम् अन्तिमावधिः अस्ति डिसेम्बर मासस्य 7मो दिवसः। स्पर्धापरिणामश्च ततोऽनन्तरं 12 दिनाङ्के घोषयिष्यते। सम्प्रति च भवतां पत्रोल्लेखः। सत्यप्रिये पत्रोल्लेखात् प्राक् स्पर्धा नियमाः नैते कथमपि विस्मरणीयाः। एवं तर्हि अस्माकं स्पर्धा नियमाः सन्ति। स्पर्धायां विधेयः गीतानुवादः शास्त्रीयनियमानाम् अपेक्षया सर्वजनग्राही सरलशब्दान्वितो भवेत्। गीतानुवादे काव्यशास्त्रीयनियमानां याथातथ्यमनुपालनं नानिवार्यम्। स्पर्धायाः औपचारिकनिर्णयघोषणातः प्राक् गीतानुवादस्य सामाजिकसञ्चारमाध्यमैः प्रसारणम् आयत्याम् अपात्रताकरं सेत्स्यति। अधिगतस्पर्धागीतप्रविष्टिषु सर्वाधिकं साम्यं भजमाना अनुवादप्रविष्टिः शास्त्रव्याकरणदृशा सर्वाङ्गपरिपूर्णा न सत्यपि पुरस्कारार्थं चेष्यते। स्पर्धानिर्णायकमण्डलस्य निर्णयः सर्वमान्यः तर्कातीतश्च भविष्यति।
अस्मिन् सप्ताहेऽपि अस्माभिः प्राप्तानि भवद्भिः प्रेषितानि पत्राणि। BS श्रीरामः वार्तावल्याः मनोरञ्जकत्वं ज्ञानप्रदायकत्वं च उल्लिख्य विद्यालयीयछात्रेभ्यः प्रेरणापूर्णतामपि विज्ञापितवान्। सीतारामदातार महोदयः कथयति यत् संस्कृतवार्तादिप्रकल्पैः संस्कृतभाषायाः प्रचारप्रसारार्थं वार्तावलीमण्डलाय वर्धापनम्। मुग्धा रिस्बूडः सूचयति यत् सम्प्रति यद्यपि सर्वाः एव वाहिन्यः आङ्ग्लानुकरणरताः वर्तन्ते, तथापि दूरदर्शनवार्तावाहिन्याः एतादृशः प्रकल्पः अवश्यमेव प्रशंसनीयः। क्यानडादेशस्य कल्गरीस्थले अभियन्त्रीरूपेण नियोगरतः अशोकशर्मा हिन्दीगीतस्य संस्कृतानुवादं प्रेषयितुं स्वीयोत्साहं सूचयति। संस्कृतानुरागिभिः प्रेक्षकैः फेस्बुक ट्विटर इति सामाजिकसञ्चारमाध्यमद्वयमपि कार्यक्रमावलोकनार्थं प्रयुज्यते इति तु वार्तावल्याः अनुदिनं लोकप्रियताम् अभिवर्धयति। वार्तावल्याः अद्यतने पदक्रमे अत्रैव विरमामः। अभिनवमङ्कमादाय नूतनपदक्रमे आगामि शनिवासरे पुनर्मिलामः। तिष्ठन्तु तावत् कुशलिनः। नमो नमः। आख्यानमद्भुतम् इदम् आद्यन्तहीनतां गतं गन्तव्यमावयोः च किं तेनैव न मया गतम्।